नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानविज्ञानकोशमिति सप्तमतम अध्यायात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारमिदीयं मे भिन्ना प्रकृतिरष्टधा। अथ श्लोकस्य पदच्छेदः। भूमिः आपः अनलः वायुः खं मनोबुद्धिः एव च अहङ्कारम् इति इयं मे भिन्ना प्रकृतिः अष्टधा। अनन्तरम् अन्वयः। मे इयं प्रकृतिः भूमिः आपः अनलः वायुः खं मनः बुद्धिः अहङ्कारः च इति अष्टधा भिन्ना एव। अन्ते सारांशश्च। पृथिव्यप् तेजोवायु आकाशरूप पञ्चभूतानि मनोबुद्ध्यहङ्काररूपाणि समष्टितत्त्वानि इति प्रकृतिः अष्टधा विभक्ता भवति। इयमेव मम प्रकृतिः इति श्लोकस्य अस्य सारांशरूपं भगवान् कृष्णः अर्जुनं प्रति उपदिशति। धन्यवादः।